श्री परमेश्वर प्रीत्यर्थं श्री मन्मथनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे तृतीयायां शुभतिथौ वासरः सौम्यवासरयुक्तायां मृच्छरो नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभहोर एवं गुण विशेषण विशिष्टायां अस्यां वर्तमानायां शुभतिथौ महीपाल गोत्रोद्भवस्य वीर वेंकट सत्यनारायण रेड्डी नामधेयस्य मम अनुकोंडी धर्मपत्न्याः प्रवीणानाम्याः मल्ली मम అని చెప్పండి कुमार्याः महीपाल गोत्रायाः प्रणतीनाम्याः सौभाग्यवती प्रणतीनाम्याः मम कुमार्याः वेदोक्त आयुषः अभिर्जत्तं कन्यादान विवाह शुभमुहूर्त आरंभकाले गणपति पूजां कलश पूजां वरुण पूजां भाषिक पूजां रक्षाबंधन पूजां चतुस्तंभ देवता पूजां नवग्रह पूजां मम कुमार्याः यावज्जीवं सुवासिनी सिद्ध्यर्थं दीर्घ सौमंगल्य प्राप्त सिद्ध्यर्थं गौरी देवी परिपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं कल्याण गौरी देवी पूजां करिष्ये नोकुडि चेप्पकम्मा गौरी पूजां करिष्ये ओम गणानान्त्वा गणपतिगणवेनामभवश्रवस्तमं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनं गणपतिं ध्यायामि ब्रह्मणा वन्दमान सदाशा सेजमानो हविर्भिः नमानो वरुणे समानाय प्रमोषिः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु भागीरथी दक्षाता पंचगंगा प्रकीर्तिताः सकल पुण्यनदी जलानां आवाहयामि ताम्रपर्णि प्रभृति गंगादि पर्यन्तं समस्त पुण्य नदी जलानां आवाहयामि पूजयामि चतुस्तंभ देवतानां आवाहयामि स्थापयामि पूजयामि आग्नेयस्तंभ देवतां
आवाहयामि नैऋति स्तंभदेवतामावाहयामि वायुस्तंभदेवतामावाहयामि आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतावे नमः तपे आदित्यादि ग्रह देवतानामावाहयामि स्थापयामि पूजयामि ईशानां जगतोऽस्य वेङ्कटेः विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवाटरसिकां तक्षान्तिसंवर्धनीं पद्मारङ्कृतपाणिवल्लभयुगां पद्मासरसां श्रियं वात्सल्यादिगुरोज्ज्वलां भगवतीं वन्दे जगन्मातरम् अलमेलमङ्गासमेत प्रसन्नश्री कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् श्रीवेङ्कटेश्वर चरणौ शरणं प्रपद्ये वेङ्कटेशमो देवो न भूतो न भविष्यति रामाय रामभद्राय रामचन्द्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् आख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामळम् सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र स्वामिनम् आवाहयामि श्रीरामचन्द्र श्रितपारिजातः समस्तकल्याणगुणाभिरामः सीतामुखाम्बोरुह चञ्चरीकः निरन्तरं मङ्गलमातनोतु ओम गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः साईश्वराय विद्महे श्रीनिवासाय धीमहि तन्नो बाबा प्रचोदयात् ध्यानमूलं गुरोर्मूर्ति मंत्रमूलं गुरोर्वाक्यम् राघवेन्द्र सद्गुरुदेवतानां सद्गुरुदेवतानाम् आवाहयामि तापयामि पूजयामि सुनवा गौरी ध्यानं करिष्ये सनः पर्षतति दुर्गाणि विश्वानामेव सिन्धुम् दुरितात्यग्निः कात्यायनां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा स्य पृथ्वी बहुलान उर्वीं भवतोकाजतनयाय शय्योः विश्वानि नो दुर्गः जातवे तच्छिन्धुन्ननावादुरितादिवर्षे ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूना तनाजितकं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्तात् नः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि गमेभ्यो अध्वरेषु सदाच्च होता नव्यच्छसत्से आञ्चाग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवे श्रीविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्त कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे
वाल्मीकिः प्रचोदयात् श्रीमिमाय सलिलानि तक्षद्वेगपति विपतिशा चतुष्पदी अष्टापति नवपति बभूविषे सहस्राक्षर परमे व्योमन् महागणपत्यादि आराधित सकल देवताभ्यो नमः। एते गन्धाक्षतधूपदीप सर्वोपचारास्सालङ्कार दशाङ्गं गुग्गुलोपेतं सुगन्धं च मनोहरम् आग्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यता धूपमाग्रापयामि उद्दीप्य सजातवेदो भग्नन्निरृतिं मम पशोगस्य मह्यमावह जीवनं च दिशो दिशः महालक्ष्मी मङ्गलदीपं दर्शयामि ॐ फलं मनोरथ फलं प्रददासि सदा नृणाम् इदं फलं ओं प्रोक्ष्या परिशिच्य फललड्डुक संयुतं भक्षभोज्य समायुक्तं नैवेद्यं प्रतिगृह्यता ओं प्रथमात्मने नमः ओं द्वितीयात्मने नमः ओं तृतीयात्मने नमः ओं चतुर्थात्मने नमः ओं पंचभूतात्मने नमः आङ्गमन्त्रमन्त्रयामि नैवेद्यानन्तरमाचमनीयं समर्पयामि कर्पूरनीराजनं सर्वमङ्गलमाङ्गल्ये ध्यानश्लोकं पठित्वा वक्र सर्वदा देवेन्द्राणि नमस्तुभ्यं देवेन्द्र प्रियभामिनी विवाह भाग्यम आरोग्यम देहि मे सौभाग्य लाभंच देहि मे कल्याण गौरी देवताय नमः ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः कल्याण गौरी देवताय नमः समस्तोपचारान् समर्पयामि बृहत्सामक्षत्रभृद्वृन्धवृष्णिनौ त्रिष्टभोजशोभितमुग्रवीणौ इन्द्रस्तोमेन पञ्चदशे
सोमेन पञ्चदशेन पञ्चमिदं वासेन सर्वरेण रक्षा क्षाबन्धनमुहूर्तस्य मुहूर्तोऽस्तु भवन्तो महान्तो न गृह्णन्तु क्षाबन्धनमुहूर्तस्य मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु కొంచెం నిరుత్తమన్నా ఓం ప్రతిష్ఠిత్యై యజా యజా ప్రతిష్ఠిత్యై ప్రతిష్ఠిత్యై యజా రజ్వా రజ్వా యజా ప్రతిష్ఠిత్యై ప్రతిష్ఠిత్యై యజా రజ్వా ప్రతిష్ఠిత్యాయతి ప్రతిష్ఠ్యై యజా రజ్వా రజ్వా యజా యజా రజ్వోత్తమాముత్తమాం రజ్వా యజా యజా రజ్వోత్తమాం రజ్వోత్తమాముత్తమాగం రజ్వా రజ్వోత్తమాంగాముత్తమాగం రజ్వా రజ్వోత్తమాంగం ఉత్తమాంగాముత్తమాముత్తమాంగమాజే దాజే గాముత్తమాముత్తమాంగమాజే ఉత్తమామిత్యుతే తాంగమాజే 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 తాం ఆజే తాంగమాజే దాజే తాం భ్రాతృవ్యాజ భ్రాతృవ్యాజ తామాజే దాజే తాం భ్రాతృవ్యాజ తాజేదిత్యా అజేతే తాం భ్రాతృవ్యాజ భ్రాతృవ్యాజ తాం తాం భ్రాతృవ్యాజ ప్రభ్రాతృవ్యాజ తాం తాం భ్రాతృవ్యాజ తాం వివాహ మహోత్సవంలో మంచు మోహన్ బాబు గారు సతీమణి నిర్మలాదేవి గారు దంపతులు తమ కోడల్ని ఆశీర్వదించబడినటువంటి సుముహూర్త సమయంలో మధుపర్కం పట్టు చీర తలంప్రాలు పట్టు చీర పట్రుమిక సకల సౌభాగ్య ముహూర్తవాద్యం వస్త్రద్వయం गौरी पूजा मुहूर्तस्तु आदित्यादीनां नवानां ग्रहाणां शुभ आनुकूल्यं भूजाति भवन्तो अहान्तो न गृह्णन्तु